पुरुष सुक्तम. श्री गणेशाय नमः. अथ पुरुष सुक्तम. सहस्रशीर्षा पुरुष सहस्रास्त्र सहस्रपात स भूमि विश्वतो ऋत्वात्यतिष्ठदक्षाङ्गुलम्. पुरुष एवेदं सर्वं यद्वेतं यच्च भव्यम् उतामृतात्वस्पेशानो यदहेना तिरोहति. एतावानस्य महिपमातो जायांच पुरुषः पादस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि. त्रिपार्धूर्ध्व उद्वेत पुरुषः पादोस्यः पुनः ततो विश्वं व्यक्रामच्छासनान शनि अभि. तस्माद्विराड जायत विराजो अधिपुरुष सहातो अत्यरिचत पश्चात् भूमि ततो पुरः. यत्पुरुषेण ऋष्विषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यं ग्रीष्म इत्थं शरद्भवि. सप्तास्यासं धरिधयश्री सप्त समिदः कृता देवा यज्ञं तन्वानः अबन्ध पुरुषं पशुं तं यज्ञं बहिर्षि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयच्छये. तस्याद्यज्ञात्सर्वभूत सम्भृतं पृषदाज्यं पशुतांशङ्क्रे वायव्यानारण्यान् ग्राम्यच्छये. तस्मादज्ञात्सर्वभूतः रुचः सामानि च निद्रे छन्दांसि जनिद्रे. तस्मादजुस्तस्मादजायतः तस्मादश्वा अजायन्त ये केचोभयादतः. गावः जज्ञिरे तस्मात्तस्माज्जाता अजावयः. यत्पुरुषं व्यदधुदः कथिदा व्यकल्पयन् मुखं किमस्य को बाहुको उरुपादा उच्यते. ब्राह्मणस्य मुखमासीद्बाहु राजन्यः कृतः उरु तदस्य यद्यच्छः पदाभ्यां शूद्रो जायत. चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत मुखादिञ्च प्राणाद्वायुर्जायत. नाभ्या आसीदन्तरिक्षं शिक्ष्णो दोषमवर्तत. पदाभ्यां भूमिर्दिशः श्रोत्रात् तथा लोकान् अकल्पयन्. वेदाहमेतं पुरुषं महात्मम् आदित्यवर्णं तमसस्तु पारे
सर्वाणि रूपाणि विचित्तधीरो नामानि कृत्वाभिवदन्यदास्ते धाता पुरस्ताद्यमुद्दा जहार शक्रप्रविद्वान् प्रतिशचतस्य तमेव विद्वान् अमृत इह भवति नान्यपन्थ्या अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन त्यह नाकं महिमान संचतः यत्र पूर्वे साध्या सन्ति देवा। व्हिडिओ कसा वाटला कमेंट्स करून जरूर कळवा आणि जर नवीन असाल तर व्हिडिओला लाईक शेअर आणि सबस्क्राईब अवश्य करा. धन्यवाद.